बुध पंचविंशतिनामस्तोत्रम्। बुधो बुद्धिं तां श्रेष्ठो बुद्धिदाता धनप्रदः। प्रियं गुकलिका श्यामः कञ्जनेत्रो मनोहरः। ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः। विबुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः। चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः। ग्रहपीडाहरो दारपुत्रधान्यपशुप्रदः। लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः। पञ्चविंशतिनामानि बुधस्य एतानि यः पठेत्। स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तद्दिने वा पठेद्यस्तु लभते स मनोगतम्। बुधो बुद्धिं तां श्रेष्ठो बुद्धिदाता धनप्रदः। प्रियं गुकलिका श्यामः कञ्जनेत्रो मनोहरः। ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः। विबुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः। चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः। ग्रहपीडाहरो दारपुत्रधान्यपशुप्रदः। लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः। पञ्चविंशतिनामानि बुधस्य एतानि यः पठेत्। स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तद्दिने वा पठेद्यस्तु लभते स मनोगतम्। बुधो बुद्धिं तां श्रेष्ठो बुद्धिदाता धनप्रदः। प्रियं गुकलिका श्यामः कञ्जनेत्रो मनोहरः। ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः। विबुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः। चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः। ग्रहपीडाहरो दारपुत्रधान्यपशुप्रदः। लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः। पञ्चविंशतिनामानि बुधस्य एतानि यः पठेत्। स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तद्दिने वा पठेद्यस्तु लभते स मनोगतम्। बुधो बुद्धिं तां श्रेष्ठो बुद्धिदाता धनप्रदः। प्रियं गुकलिका श्यामः कञ्जनेत्रो मनोहरः। ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः। विबुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः। चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः। ग्रहपीडाहरो दारपुत्र
पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तु लभते स मनोगतम्। बुधो बुद्धिं तां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियं गुकलिका श्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विबुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञो ज्ञानिनायकः ग्रहपीडाहरो दारपुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तु लभते स मनोगतम्। बुधो बुद्धिं तां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियं गुकलिका श्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विबुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञो ज्ञानिनायकः ग्रहपीडाहरो दारपुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तु लभते स मनोगतम्। बुधो बुद्धिं तां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियं गुकलिका श्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विबुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञो ज्ञानिनायकः ग्रहपीडाहरो दारपुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तु लभते स मनोगतम्। बुधो बुद्धिं तां श्रेष्ठो बुद्धिदाता धनप्रदः
प्रियङ्गुकलिका श्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विबुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरो दारपुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तु लभते स मनोगतम्। बुधो बुद्धिं तां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिका श्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विबुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरो दारपुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तु लभते स मनोगतम्। बुधो बुद्धिं तां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिका श्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विबुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरो दारपुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तु लभते स मनोगतम्। बुद्धो बुद्धिं तां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिका श्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विबुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानी ज्ञानिनायकः ग्रहपीडाहरो दारपुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः
पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तद्दिने वा पठेद्यस्तु लभते समनोगतम्। इति श्रीपद्मपुराणे श्रीबुधपञ्चविंशतिनाम स्तोत्रम्।